उवाच। प्रणम्य शिरसा देवं स्वयंभुं परमेश्वरम् एकं सर्वगतं देवं सर्वदेवमयं विभुं रुद्रवर्म प्रवक्ष्यामि अङ्गप्राणस्य रक्षये अहोरात्रमयं देवं रक्षार्थं निर्मितं पुरा रुद्रो मे चाग्रतः पातु पातु पाशो हरस्तथा शिरो मे ईश्वरः पातु ललाटं नीललोहितः नेत्रयोस्त्रम्बकः पातु मुखं पातु महेश्वरः कर्णयो पातु मे शम्भु नासिकायां सदाशिवः वागीश पातु मे जीवाम् ओष्ठौ पातु अम्बिकापति श्रीकण्ठ पातु मे ग्रीवां बाहुश्चैव पिनाकघृत् हृदयं मे महादेवः ईश्वरो व्यातस्तनान्तरं नाभिं कटिं च वक्षश्च पातु सर्वम् उमापतिः बाहुमध्यान्तरं चैव सूक्ष्मरूपः सदाशिवः स्वरं रक्षतु सर्वेषु गात्राणि च यथाक्रमम् वज्रशक्तिधरं चैव पाशाङ्कुशधरं तथा गण्डशूलधरं नित्यं रक्षतु त्रिदशेश्वरः प्रस्थानेषु पदै चैव वृक्षमूले नदीतटे सन्ध्यायां राजभवने विरूपाक्षस्तु पात मां शीतोष्णादथ कालेषु तुहीनाद्रुमकण्टके निर्मनुष्ये समे मार्गे त्राहि मां वृषभध्वज इत्येतद्रुद्रकवचं पवित्रं पापनाशिनं महादेवप्रसादेन दुर्वासो मुनिकल्पितं ममाख्यातं समासेन न भयं विन्दति क्वचित् प्राप्नोति परमारोग्यं पुण्यमायुष्यवर्धनम् विद्यार्थी लभते विद्यां धनार्थी लभते धनं कन्यार्थी लभते कन्यां न भयं विन्दते क्वचिद् अपुत्रो लभते पुत्रं मोक्षार्थी मोक्षमाप्नुयात् त्राहि त्राहि महादेव त्राहि त्राहि त्रयीमय त्राहि मां पार्वतीनाथ त्राहि मां त्रिपुरन्तक पाशं खड्वाङ्गदिव्यास्त्रं त्रिशूलं रुद्रमेव च नमस्करोमि देवेश त्राहि मां जगदीश्वरः शत्रुमध्ये सभामध्ये ग्राममध्ये ग्रहान्तरे गमनागमने चैव त्राहि मां भक्तवत्सल त्वं चित्तं त्वं मानसं च त्वं बुद्धिस्त्वं परायणम् कर्मणा मनसा चैव त्वं बुद्धिश्च यथा सदा ज्वरभयं छिन्दि सर्वज्वरभयं छिन्दि ग्रहभयं छिन्दि सर्वशत्रुन्निवर्त्यापि सर्वव्याधिनिवारणं रुद्रलोकं स गच्छति रुद्रलोकं स गच्छत्योन्नम् इति स्कन्दपुराणे दुर्वासप्रोक्तं श्रीरुद्रकवचम्।